दशकं 87 नारायणाखिल गुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः। कुचेलनामा भवतः सतीत्यथा गतस्य सान्धे पनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चेत् जयं समेयुषी कदाचिदूचे बदवृत्तिलब्धये रमापति किं न सखा निषेव्यते इति ऋतोऽयं प्रियया शुधार्थया जुगुप्समानोऽपि धने मदावहे तदा त्वदा लोको न कौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च विजितं करे गृहीत्वा कथयः पुराकृतं यदीन्द्रनार्थं गुरुधारचोदितैरपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशा महासुखं बतापरेद्युर्द्रविणं विना ययौ विचित्ररूपस्तव कल्वनुग्रहः यद् ययाचेष्य मदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नदीः पुनः क्रमादपश्यन् मणिधिभ्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभा सखीपरीता मणिहेमभूषिता बुबोध च त्वत्करुणां महाद्भुताम् सरत्नशालासु वसन्नभिस्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीशहरस्व मे गदान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।